अनुपलब्धि प्रमाणं पश्यामः। प्रमाणेषु अंतिमं प्रमाणम् अनुपलब्धिः। भाट्टमीमांसकमते षट् प्रमाणानि स्वीक्रियन्ते। प्रत्यक्षम्, अनुमानं, शब्दः, उपमानम्, अर्थापत्तिः, अनुपलब्धिश्च इति। प्राभाकरमते पंच प्रमाणानि स्वीक्रियन्ते अनुपलब्धिं विहाय। नैयायिकमते चत्वारि प्रमाणानि स्वीक्रियन्ते प्रत्यक्ष, अनुमान, उपमान, शब्दाः प्रमाणानि इति न्यायसूत्रम्। प्रत्यक्षम् अनुमानम् इति प्रमाणद्वयमेव स्वीकुर्वन्ति वैशेषिकाः। एवमेव प्रत्यक्षम् अनुमानञ्च स्वीकुर्वन्ति बौद्धाः। प्रत्यक्षम् एव एकं प्रमाणम् इति स्वीकुर्वन्ति चार्वाकाः इति स्थितिः। अंतिमं प्रमाणम् अनुपलब्धि प्रमाणं पश्यामः। अनुपलब्धिः इति विषये तत्र प्रधान भेदः नैयायिकानां एतेषाञ्च। अनुपलब्धिं नैयायिकाः अपि सहकारित्वेन स्वीकुर्वन्ति, परन्तु भाट्टमीमांसकमते अनुपलब्धिः पृथक् प्रमाणं, सा च योग्यानुपलब्धिः इति उच्यते। नैयायिकमतेपि योग्यानुपलब्धिः इत्येव उच्यते, परन्तु एते योग्यानुपलब्धौ या योग्यता अस्ति सा योग्यता ज्ञातव्या इति वदन्ति। पुनः वदामि, योग्यानुपलब्धिः इत्यत्र योग्या चासौ अनुपलब्धिः इति विग्रहः। तत्र अनुपलब्धौ या योग्यता वर्तते सा योग्यता ज्ञातव्या इति वदन्ति। एवं स्थिते वयं पश्यामः। अथोपलम्भयोग्यत्वे सत्यप्यनुपलम्भनम् अभावाख्यं प्रमाणं स्यात् अभावस्यावबोधकम् इति। तत्र अभावोपि इति आरभ्य भाष्ये, शबरस्वामी भाष्ये अस्य अनुपलब्धि प्रमाणस्य अभावः इति निर्देशः कृतः वर्तते। पंक्तिं पठित्वा अहं वर्णयामि, यतः अनुपलब्धि विषये बहवः विषयाः सन्ति, तान् सर्वानपि अस्मिन् ग्रन्थे ग्रन्थकारः क्रोडीकृत्य उक्तवान्। अथोपलम्भयोग्यत्वे भूतले घटः नास्ति इति अभावस्य ज्ञानं भवति। अयं घटः उपलम्भयोग्यः वर्तते, प्रत्यक्षयोग्यः अस्ति, तथापि नोपलभ्यते। इदं प्रमाणम् अभावाख्यम्। उपलब्धि अभावः अनुपलब्धिः। अनेन प्रमाणेन अभावो बोध्यते इति। तत्र अनुपलम्भः करणम्। अनुपलब्धो नाम अनुपलब्धि। तस्य च ज्ञानाभावरूपत्वात् अभावप्रमाणमित्युच्यते। अभावप्रमाणमिति शबरस्वामी उक्तवान्। कुतः इति चेत् अनुपलब्धिः नाम उपलब्ध्यभावः किल, अतः अभावप्रमाणम् इति शबरस्वामिना उक्तम् अस्ति। तत्र अनुपलब्धिः इति वर्तते किल, योग्यता विशेषणं वर्तते। योग्यतायाः ज्ञानम् अपेक्षितं। विषयं तदधीनांश्च सन्निकर्षादिकान् विना उपलम्भस्य सामग्री संपत्ति खलु योग्यता। प्रतियोगिनः योग्यता नाम कः इति चेत्, प्रतियोगिनः योग्यता अनुपलब्धौ विशेषणं। किञ्चित् कठिनं भवति। प्रतियोगिनी योग्यता इति तु नोच्यते,
प्रतियोगिनः या योग्यता सा अनुपलब्धौ विशेषणम् इति उच्यते। तं विषयं पश्यामः अनन्तरं। का नाम योग्यता? घटः विषयः, प्रत्यक्षे घटः विषयः कारणं, विषयं विना प्रत्यक्षं न भवति। विषयाधीनाः सन्निकर्षादयः, विषयः अस्ति चेदेव इन्द्रियसन्निकर्षः भवितुमर्हति। विषयः नास्ति चेत् इन्द्रियसन्निकर्षः कथं भवितुमर्हति? सन्निकर्षस्तु द्वयोरेव खलु भवितुमर्हति। विषयाधीन सन्निकर्षादिः एतत् सर्वं विहाय उपलम्भस्य सामग्री संपत्तिः, ज्ञानस्य सामग्री संपत्तिः का चक्षुषः उन्मीलनं कर्तव्यम्, आलोक संबंधः अपेक्षितः, मनः प्रणिधानं व्यासंगः अपेक्षितः। एतत् सर्वम् अस्ति चेत् घटः नोपलभ्यते चेत् घटाभावस्य ज्ञानं भवति इत्यर्थः। सा च ज्ञाततया अभावज्ञानस्य सहकारिणी, इयं ज्ञातता अभावज्ञानस्य सहकारिणी भवति ज्ञाततया। अयं नूतनः विषयः। योग्यतायाः ज्ञानम् अपेक्षितम्। सा ज्ञाततया अभावज्ञानस्य सहकारिणी। अज्ञातः अनुपलम्भस्तु, अनुपलब्धेः ज्ञानं नापेक्षितम्। मम घटस्य अनुपलब्धिः अस्ति इति मया न ज्ञातव्यम्, परन्तु मम योग्यता अस्ति इति मया ज्ञातव्यम्। अत्र घटः ग्रहीतुं शक्यते, घटग्रहणार्थं योग्यता अस्ति इति तु मया ज्ञातव्यम्। तत्र तदेव लिखति स्वयं ग्रंथकारः, विषयभूतं घटं तदधीनाश्च इन्द्रियसन्निकर्षादीन् विना यत् चक्षुरुन्मीलन आलोक संपात मनः प्रणिधानादिकं, मनः प्रणिधानादि इत्यत्र आदिशब्देन आत्ममनस्संयोगः अपि स्वीक्रियते। घटोपलम्भ कारणं तत्सर्वम् इदानीमेव सञ्जातम्, एतत् सर्वम् अस्ति इति अवगमे सति अवगता योग्यता, अवगतया योग्यतया सहकृतः सन् घट अनुपलम्भः घटाभावं बोधयति इत्येवं सर्वत्र द्रष्टव्यम् इति। योग्यत्वावगमार्थं हि सूक्ष्मार्थाभाव वेदने सूक्ष्म बोधक नेत्रांशु संपातार्थं प्रयत्यते। पश्यतु, अयं पुरुषः योग्यत्वं ज्ञातुं, वस्तुतः अयं घटः योग्यो वा न वा इति प्रथमतः तत्र योग्यत्वं अस्ति वा न वा इति प्रथमतः चिन्तयति। यदि योग्यत्वं तेन नावगम्यते, अनुपलब्धेः सत्त्वेन किमपि प्रयोजनं नास्ति। उदाहरणं वदामि, ईश्वरः नास्ति इति अस्माभिः अनुपलब्ध्या ग्रहीतुं शक्यते वा? न शक्यते। कुतः? ईश्वरः अस्ति चेत् अस्माभिः ग्रहीतुं शक्यते वा? घटादिवत् न शक्यते। तर्हि ईश्वरे योग्यता नास्ति इति अयं जानाति चेत्, योग्यतायाः ज्ञानं नास्ति चेत् ईश्वरस्य अनुपलब्धिमात्रेण ईश्वरः भावः अस्माभिः ज्ञातुं न शक्यते। तदेव लिखितं, क्वा योग्यं बाध्यते शृङ्गं क्वानुमानम् अनाश्रयं, क्वा योग्यं बाध्यते उस्माञ्जलिकारेण उक्तमस्ति। अस्तु, योग्यत्व अवगमार्थं हि सूक्ष्मार्थ अभाव वेदने सूक्ष्म बोधक नेत्रांशु संघातार्थं प्रयत्यते। सः सूक्ष्म पदार्थाः सन्ति, तेषां पदार्थानाम् अभावं ज्ञातुं प्रथमतः
योग्यता अवगन्तव्या। एते पदार्थाः न सन्ति इति वयं जानीमः चेत् एतेषां पदार्थां प्रथमतः योग्यता अस्ति वा, पदार्थानां प्रथमतः योग्यता अस्ति वा न वा इति चिन्तयामः। योग्यता अस्ति वा न वा इति कथं चिन्तनीयं? प्रयत्नः कर्तव्यः। आलोकसंयोगः अस्ति, मनःप्रणिधानम् अस्ति, तत्र सर्वम् अस्ति, प्रयत्नः। योग्यत्वस्य च सन्देहे योग्यत्वसन्देहः भवति। अयम् ईश्वरः योग्यो वा न वा? केचन वदन्ति ईश्वरः प्रत्यक्षीकर्तुं शक्यते, केचन वदन्ति ईश्वरः प्रत्यक्षः न भवति इति वदन्ति इति मन्यताम्। तदानीम् अस्य सन्देहो भवति, ईश्वरः योग्यो वा न वा? तदानीं वा ईश्वरः योग्यो न, ईश्वरविषये त्यजतु, घटविषये पश्यामः। घटः योग्यो वा न वा इति सन्देहः। घटः योग्यो न इति निश्चयः जायते इति मन्यताम्। तदानीम् अभावेपि सन्देहः भवति, घटः अस्ति वा न वा? घटो नास्ति इति भ्रमः वा भवति। उदाहरणम् उच्यते, यथा तमसि भ्रष्टम् अन्विष्यन् अंधकारे कश्चन पदार्थः पतितः, अंगुलीयकं पतितम्, अन्विषति। तदानीं कराभ्याम् अंगुलीयकं, कराभ्यां स्पृष्ट्वा पश्यति। तदानीं वदति सर्वोर्वी स्पर्श संदेह अभावेप्यस्ति संशयम्। सर्वम् ऊर्वी तलं मया स्पृष्टं वा न वा इति सन्देहः भवति। सन्देहः भवति चेत् किं वदति सः? अनन्तरं तत्र अङ्गुलीयकम् अस्ति वा न वा इति मम सन्देहः वर्तते। यतः सर्वं मया स्पृष्टं वा न वा इति ममैव सन्देहः वर्तते, यतः गाढान्धकारः आसीत् इति वदन्ति। एवं सर्वं न स्पृष्टं, सर्वं स्पृष्टम् इति मनुते, तथैव सर्वतः अस्पर्शे मत्वा सर्वाभिमर्शनं सर्वं स्पृष्टम् इति मन्यते। तदानीं किं भवति? सत एव अङ्गुलीयस्यापि अभावं बुध्यते भ्रमात्। अङ्गुलीयकं तत्र अस्ति, भ्रष्टं तत्र पतितम्, अङ्गुलीयकं तत्र अस्ति, परन्तु अङ्गुलीयकं नास्ति इति भ्रमः भवति, अङ्गुलीयकम् अस्ति वा न वा इति संशयो वा भवति। तस्मात् योग्यत्वनिश्चयः अपेक्षितः अनुपलब्धेः प्रमाणस्य योग्यत्वनिश्चयः सहकारी भवति। प्रमाणशब्दः नित्यनपुंसकलिङ्गशब्दः। करणाधिकरणयोश्च भावेव यदि ल्युट् भवति तदानीमपि नपुंसकलिङ्गमेव भवति, परन्तु प्रमाणायाम् इति प्राचीनग्रन्थे वर्तते प्रयोगः। अनुपलम्भस्तु द्विविधः, प्रमाणाभावरूपः स्मरणाभावरूपश्च। अनुपलब्धिः द्विविधा वर्तते, प्रमाणाभावरूपा अनुपलब्धिः, स्मरणाभावरूपा। तत्र भगवता भाष्यकारेण शबरस्वामिना किमुक्तं? प्रमाणपञ्चकाभावः अनुपलब्धिः इत्युक्तं। प्रत्यक्षाभावः, अनिमित्यभावः, शाब्दबोधाभावः इति रीत्या उपपादनं कृतं। तथा शास्त्रदीपिकायाम् आचार्येण उपपादितं च। अयं तु लघुग्रन्थः, तत्र सामान्यतः उपपाद्यते। तत्र प्रत्यक्ष प्रमाणाभावरूपात् अनुपलम्भात् घटाद्यभावज्ञानम् उक्तम्। प्रत्यक्ष प्रमाणाभावः अनुपलब्धिः, तत्र घटाभावज्ञानं भवति इति प्रसिद्धमेव। अनुमिति विषये उदाहरणम् एकं तत्र उक्तं वर्तते। कथं भवति इत्युक्तौ, कश्चन पुरुषः उलूकस्य विषये चिन्तयति।
दिवाभीतः इति तस्य नाम। रूपदर्शन बोधकं रूपदर्शनम् अस्माकम् अस्ति। इदानीं भवतः रूपदर्शनम् अस्ति, भवान् रूपं दृष्टवान्। मया भवान् रूपं दृष्टवान् इति कथं ज्ञायते? भवदीय चेष्टादिना अनुमीयते अनुमीयते। एतादृश अनुमितिः नास्ति। एतादृश अनुमितिः कुत्र नोत्पद्यते? दिवाभीत विषये नोत्पद्यते, उलूकस्य विषये नोत्पद्यते। दिवा दिवा उलूकः रूपं न पश्यति इति अनुपलब्धि प्रमाणेन अस्माभिः ज्ञायते। अनुपलब्धि प्रमाणेन ज्ञायते इत्यत्र अनुपलब्धिः कीदृशी? अनुमित्यभाव रूप अनुपलब्धिः। अनुपलब्धि प्रमाणेन ज्ञायते दिवा रूपदर्शनाभावः उलूकनिष्ठः इति तत्र वदन्ति। स्मरण एवं अन्य प्रमाण विषयेपि शाब्दबोधाभावः अपि अनुपलब्धिः भवति इति वदति। उपमित्यभावोऽपि अनुपलब्धिः भवितुमर्हति, अर्थापत्यभावोऽपि अनुपलब्धिः भवितुमर्हति, स्मरणाभावः अपि अनुपलब्धिः भवति इति अत्र उच्यते। यत् तार्किकैः नाङ्गीक्रियते। तार्किकाः अनुपलब्धिं पृथक् प्रमाणत्वेनैव नाङ्गीकुर्वन्ति इति अन्यदेतत्। स्मरणाभाव विषये उदाहरणं ग्रन्थकारेण उच्यते। पश्यतु, कश्चन पुरुषः प्रातः कुत्रचित् गतवान्, अनन्तरं सायंकाले केनचित् पृच्छते, प्रातः अत्र मैत्रः आसीद् वा इति कश्चन पृच्छति। सः वदति, प्रातः इह मैत्रः नासीत् इति सः स्मृत्वा वदति। स्मृत्वा वदति, क्षन्तव्यम्, इति सः जानाति, ज्ञात्वा वदति। इदं ज्ञानं स्मरणाभावेन भवति। तत्र प्रातःकाल विशिष्टस्य चैत्रस्य मैत्रस्य सायंकाले दर्शनयोग्यत्वं तु नास्ति, स्मरणयोग्यत्वं तु अस्ति। स्मर्तुं सः शक्यते। प्रातःकाल विशिष्टो मैत्रः इदानीं द्रष्टुं न शक्येत, परन्तु स्मर्तुं शक्यते। एवञ्च योग्यता, अयं स्मर्तुं योग्यः इति योग्यता ज्ञानम् अस्ति, परन्तु स्मरणाभावः वर्तते, न स्मर्यते। एवञ्च स्मरणाभावः स्मरणयोग्यत्वविशिष्टः अनुपलब्धिः इति उच्यते। तदानीं प्रातःकाल विशिष्ट मैत्राभावः अनुपलब्धि प्रमाणेन तत्र ज्ञायते इति उच्यते। तार्किकाः अत्र अनुमानं स्वीकुर्वन्ति। ते तावत् अभावः प्रत्यक्षगम्यः अनुमानगम्यः इति रीत्या ते व्यवहरन्ति। अभावस्य ज्ञानार्थम् अतिरिक्तं प्रमाणं ते न उररी चक्रुः। अतः तेषां मते अंतिम उदाहरणं यदस्ति, स्मरणाभावरूपेण अनुपलब्धि प्रमाणेन प्रातःकाल विशिष्ट मैत्राभावः गृहीतः इति यदस्ति, तत्र तेषां विप्रतिपत्तिरस्ति, तेषां तत्र सहमतिः नास्ति। ते किं वदन्ति, अनुमानम् अत्र प्रमाणम् इति वदन्ति ते।
एते वदन्ति तत्र अनुपलब्धि प्रमाणमेव बलात् स्वीकर्तव्यम् इति। सायंकाले प्रातःकालीन अभावज्ञानम् इन्द्रियजन्यं न भवति। प्रातःकाले अभावः इति यत् ज्ञानम् इन्द्रियजन्यं न भवति, प्रातःकाल विशिष्टस्य अभावस्य इदानीम् अभावात् तत्र उच्यते स्मरणाभावेन अभावस्य प्रातःकाल विशिष्टस्य मैत्रस्य अभावः। अतः प्रातःकाल विशिष्टः मैत्राभावः अनुमीयताम् इति चेत् तत्र वदन्ति, तत्र सूक्ष्मः विषयः वर्तते। स्मरणाभावस्य ज्ञातुम् अशक्यत्वात् किं वक्तव्यं भवता? मैत्रः प्रातःकाले इह नासीत्, स्मर्तव्यत्वे सति अस्मरणात् इति वक्तव्यम्। स्मर्तुं योग्यत्वे सति अस्मरणात् इति वक्तव्यम्। स्मरणाभावः कथं भवता ज्ञातुं शक्यते? स्मरणाभावः कथं ज्ञातुं शक्यते? स्मरणाभावात् इति किल उच्यते। स्मरणाभावः हेतुः कथं भवता ज्ञातः? अनुमाने हेतुज्ञानम् अपेक्षितं किल। हेतुः भवता कथं ज्ञातः इति प्रश्नः। तत्र नैयायिकः एवं वदति, स्मरणाभावः हेतुः न भवितुं क्षन्तव्यं। तत्र मीमांसकः वदति स्मरणाभावः हेतुः ज्ञातुं न शक्यते इति। नैयायिकः वदति स्मरणाभावः कुतः ज्ञातुं न शक्यते? स्मरणम् अस्ति चेत् उपलभ्येत, नोपलभ्यते स्मरणं नास्ति इति अस्माभिः प्रत्यक्षेण ज्ञातुं शक्यते किल इति चेत् तत्र मीमांसकः वदति वयं ज्ञानस्य अतीन्द्रियत्वं ब्रूमः। ज्ञानम् अनुव्यवसायेन ज्ञातुं शक्यते इति भवन्मतम्। अस्माकं मते ज्ञानं मनसा न गृह्यते, ज्ञानं प्रत्यक्षं नास्ति। भवतां मते ज्ञानं प्रत्यक्षं, ज्ञानाभावोऽपि प्रत्यक्षः। तदेव लिखति स्मृत्यभावं मनोग्राह्यम् इच्छन्ति किल तार्किकाः। स्मृतिः स्मरामि इति प्रत्यक्षग्राह्यः, स्मरणाभावोऽपि प्रत्यक्षग्राह्यः। यो गुणः यदिन्द्रियग्राह्यः तन्निष्ठा जातिः तदभावश्च तेनैव इन्द्रियेण गृह्यते इति प्रसिद्धः न्यायः किल। अतः स्मृत्यभावं मनोग्राह्यम् इच्छन्ति किल तार्किकाः, तच्च अयुक्तं। वयं तावत् ज्ञान अप्रत्यक्षवादिनः। वयं ज्ञानम् अप्रत्यक्षम् इति ब्रूमः। ज्ञानम् अप्रत्यक्षं चेत् स्मृतिरपि ज्ञानमेव, तदपि अप्रत्यक्षं। स्मृतिरूपं ज्ञानमपि अप्रत्यक्षं, तदभावः अपि अप्रत्यक्षः। तर्हि स्मरणाभावात् इति कथं वक्तुं शक्यते? हेतोः ज्ञानमेव नास्ति। मनः प्रत्यक्षगम्यत्वं ज्ञानानां वारयामहे ततश्च तदभावोऽपि मनसा गृह्यते कथं? मनः प्रत्यक्षगम्यत्वं ज्ञानानां नास्ति चेत् ज्ञानाभावः मनसा कथं गृह्येत इति। यो गुणः इति मया उक्तं किल। ज्ञानं मनसा गृह्यते चेत् ज्ञानाभावः मनसा गृह्येत। स्मरणमपि ज्ञानं, तत् मनसा गृह्यते चेत् तदभावः मनसा गृह्येत। तर्हि हेतुज्ञानमेव भवतां मते नास्ति इति उक्तवान्। तत्र उदयनाचार्यैः कश्चन श्लोकः उक्तः। प्रतिपत्तेरपारोक्ष्याद् इन्द्रियस्यानुपक्षयाद् अज्ञातकरणत्वाच्च भावावेशाच्च चेतसः इति। अत्र चत्वारि कारणानि उक्तानि। अनुपलब्धिः पृथक् प्रमाणं न इत्यत्र विषये न्यायकुसुमाञ्जलि ग्रन्थः ईश्वर साधनार्थम् आगतः। तत्र
प्रसंगात् बहवो विषयाः चर्चिताः। प्रयोगस्तु अभावः प्रत्यक्षः अपरोक्ष प्रतीतत्वात् अभावः प्रत्यक्षः अपरोक्ष प्रतीति विषयत्वात् प्रतिपत्तेः अपारोक्ष्यात् घटवत् घटः यथा प्रत्यक्षेण गृह्यते तथा अभावोऽपि प्रत्यक्षेण गृह्यते इति अनुभवसिद्धम्। तत्र अभावस्य अपरोक्ष प्रतीतत्वाभावात् स्वरूपासिद्धो हेतुः। अपरोक्ष प्रतीतत्वम् एव नास्ति हेतुः। इदम् अयं हेतुः अभावे नास्त्येव असिद्धिर्दोषः भवति। भूतलादेस्तु अपरोक्षत्वात् अभावस्यापि तत्त्वभ्रम एव आयुष्मताम् इति। तर्हि अभावः प्रत्यक्षः इति अनुभवः वर्तते किल इति चेत् तत्र वदति भूतले घटो नास्ति इति ज्ञानं भवति। तत्र भूतलं प्रत्यक्षम् इति कृत्वा तत्सन्निहितस्य घटाभावस्यापि प्रत्यक्षत्व भ्रमः भवतां भवति इति उक्तमस्ति। अतः प्रतिपत्तेः अपारोक्ष्यात् इति तु खण्डितम्। इन्द्रियस्य अनुपक्षयात् इत्युक्तं तत् खण्ड्यते। पश्यतु अभावज्ञानं प्रत्यक्षं भवति अनुपक्षीण इन्द्रियजन्यत्वात्। इन्द्रियं किं करोति सन्निकृष्टं भवति विषयेण सन्निकृष्टं भवति। सन्निकर्षे सति विषयस्य निर्विकल्पकं जायते तदनन्तरं सविकल्पकं जायते इति अस्माभिः उक्तं। निर्विकल्पकं प्रत्यक्षं भवति सविकल्पकं प्रत्यक्षं न भवति इति बौद्धाः। परन्तु वयं किं ब्रूमः सविकल्पकमपि प्रत्यक्षं। यतः इन्द्रियम् अनुपक्षीणम् इंद्रिय व्यापारः अनुवर्तते सविकल्पकपर्यन्तम्। अतः निर्विकल्पकमिव सविकल्पकमपि प्रत्यक्षम् इति वयं यथा ब्रूमः तथा अभाव प्रत्यक्षमपि अनुपक्षीण नाम इन्द्रियं तावत् अनुवर्तते कंटिन्यूस। इन्द्रियं तावत् स्वकार्यं कुर्वदेव वर्तते। घटज्ञानवत् इति यथा घटः प्रत्यक्षः घटज्ञानमपि प्रत्यक्षमेव भवति किल क्षन्तव्यं। घटज्ञानं यथा घटविषयकसविकल्पकं प्रत्यक्षम् इत्युच्यते तद्वत् इति। तत्र विशेषासिद्धम् इति वदति। अयं हेतुः अयुक्तः कुतः विशेषासिद्धः इति दोषः अत्र भवति। विशेषासिद्धो नाम विशेषणा सिद्धिः इत्यर्थः। योग्यानुपलब्धिः इत्यस्ति किल। योग्यता क्षन्तव्यं विशेषणा सिद्धिः विशेषणस्य असिद्धिः इत्यर्थः। कथम् इति चेत् पश्यतु पूर्वोक्त योग्यता सिद्धौ उपक्षीणम् इहेन्द्रियम्। इन्द्रियं तावत् योग्यानुपलब्धि इत्यत्र योग्यता सिद्धि पर्यन्तमेव इन्द्रियं प्रवर्तते। पूर्वोक्त योग्यता सिद्धौ इन्द्रियम् उपक्षीणम्। ग्राह्या च अभावबोधार्थं योग्यता तार्किकैरपि। तार्किकाणां मतेपि अभावज्ञानार्थं योग्यता प्रतियोगिनः योग्यता ज्ञातव्या भवति। योग्यतायाः ज्ञानार्थम् इन्द्रियम् अपेक्षितं स्यात्। अभावज्ञानार्थम् इन्द्रियं नापेक्षितं। का नाम योग्यता प्रतियोगी सत्व प्रसंजन प्रसंजित प्रतियोगिकत्वम् अनुपलब्धौ योग्यता इति तार्किकाः वदन्ति। परिष्कारः भवतां मास्तु। विषयः पूर्वमेव उक्तः। नाम प्रतियोगिनः इन्द्रियसन्निकर्षं विहाय प्रतियोगी नाम विषयः अत्र घटः
इंद्रिय सन्निकर्षं विहाय तद्ग्रहण सामग्री सर्वापि वर्तते चेत् अलम् सा सामग्री संपत्तिः योग्यता इति उच्यते। तदेव अत्र योग्यतां कथं गृह्णन्ति नैयायिकाः यद्यत्र घटः स्यात् तर्हि भूतलम् इव अद्रक्ष्यत यद्यत्र घटः अभविष्यत् भूतलमिव अद्रक्ष्यत इति तत्र तर्कः। तेन तर्केण योग्यता गृह्यते नाम घटभिन्नं सर्वमपि अत्र अस्ति। एतादृश तर्कः कुत्र कर्तुं शक्यते? अन्धकारे कर्तुं शक्यते वा? चक्षुः निमील्य कर्तुं शक्यते वा? मनः प्रणिधानं विना कर्तुं शक्यते वा? एतत् सर्वम् अस्ति चेदेव एतादृश तर्कः कर्तुं शक्यते। मया परीक्षा लिख्यते, अहं पास् भवामि। परीक्षा लिख्यते, सर्वं मया कृतम् अस्ति, मम तत्र उत्तीर्णता भवतु इति तत्र विचारयितुं शक्यते। मया परीक्षा न लिखिता, मम उत्तीर्णता भवतु इति कथम् अहं चिन्तयितुं शक्नोमि? अतः घटं विहाय अन्यत् सर्वम् अस्ति चेत् एतादृश तर्कः भवति। अत्र घटः नास्ति, घटः अस्ति चेत् गृह्येत इति तर्कः। एतादृश आपत्तिः कुत्र कर्तुं शक्यते? तत्रैव एतादृश आपत्तिः यत्र कर्तुं शक्यते तत्र विद्यमाना अनुपलब्धिरेव अभावज्ञानस्य कारणम्। एतादृश आपत्तिः अंधकारे कर्तुं न शक्यते, चक्षुः निमीलने कर्तुं न शक्यते। अस्तु, अस्ति चेत् उपलभ्येते इत्यस्य कोऽर्थो विचार्यताम्। घटः अस्ति चेत् उपलभ्येत इति उच्यते किल, तस्य कः अर्थः? घटः अत्र अस्ति चेत् उपलभ्येत इति किल तर्कः भवता उच्यते। तस्य अर्थः कः? घटभिन्नः सर्वोऽपि ज्ञानकारणम् अत्र अस्ति इत्यर्थः। अत्र अस्ति इत्यर्थः। एवञ्च भवता यत् अनुमानम् उक्तं तत् अयुक्तम्। इन्द्रियं तावत् योग्यतायाः ग्रहणे एतादृश योग्यता अस्ति किल, घटभिन्न सर्वसामग्री संपत्तिरूप योग्यतायाः ग्रहणे इन्द्रियम् उपक्षीणं तस्य कार्यं तावदेव। अभावस्तु अनुपलब्ध्या गृह्यते। इन्द्रियस्य अनुपक्षया इत्यस्य समाधानम् उक्तम् अज्ञातकरणत्वाच्च इति। सः वदति उदयनाचार्यः, आचार्य शब्देन श्लाघ्यमानः महान् आचार्यः, सः वदति अभावज्ञानं प्रत्यक्षम् अज्ञातकरणत्वात्। कारणम् अज्ञातं भवति। पश्यतु, अस्माकं चक्षुः अस्ति, कारणं भवति घटस्य ग्रहणे। सर्वोऽपि प्रथमतः कारणं चक्षु गृहीत्वा घटं गृह्णाति वा? न, तथा न गृह्णाति। अनुमितो पश्यतु, व्याप्तिं गृहीत्वा वह्निम् अनुमिनोति। उपमितौ सादृश्य गृहीत्वा उपमिनोति। एवमेव अस्ति। पदं शब्दं ज्ञात्वा शब्दबोधं प्राप्नोति। सर्वत्र ज्ञातकरणकत्वम् अस्ति, अत्र ज्ञातकरणकत्वं नास्ति। प्रत्यक्षे अभावस्थलेपि अज्ञातकरणकत्वमेव अस्ति। अतः अभाव प्रत्यक्षः इत्युक्तम् आचार्यैः। तदुक्तं स्मृतौ अनेकान्त्यात् इति। स्मृतौ व्यभिचारः न, स्मृतौ अपि अज्ञातकरणकत्वम् अस्ति। स्मृतौ किं कारणं? संस्कारः कारणं। संस्कारः अस्माकम् आत्मनि वर्तमानः। अयं संस्कारः अस्ति इति अस्माभिः ज्ञायते वा? संस्कारो हि स्मृतौ हेतु स च अज्ञातो अबोधकः। अज्ञातकरणाप्येवं स्मृतिर्नाध्यक्षतां गता इति। नैयायिकास्तु एवं वदेयुः। प्रमा विषये अयं निर्बन्धः।
अज्ञातकरणकं ज्ञानं प्रमा चेत् प्रत्यक्षं भवति इत्यर्थः। स्मृतिः प्रमा नास्ति इति स्मृतेर्याथार्थ्यम् अपि कुतः इति पृच्छति उदयनाचार्यः। प्रमात्वं स्मृतेः न स्वीकुर्वन्ति, अतः स्मृतिन्यायः अत्र न भवति। भवति चेदपि तेषां मते अनुभवः करणम् इत्युच्यते। विषयस्य अनुभवः करणम् इत्युच्यते। अनुभवविषयः ज्ञातः विषयः करणम् इत्युच्यते चेत् स्मृतौ व्यभिचारः वक्तुं न शक्येत। परन्तु संस्कारः करणम् अनुभवः करणं स्वरूपसन् इति स्वीक्रियते चेत् अयम् आक्षेपः संगच्छते। अभावज्ञानं भावरूप करणाविष्ट मनोजन्यं ज्ञानत्वात् इति अंतिम युक्तिः उदयनाचार्योक्ता भावावेशाच्च चेतसः इति। पश्यतु, चेतः नाम मनः। मनः भावरूपकरणयुक्तमेव अभावज्ञानं जनयति ज्ञानत्वात् ज्ञानान्तरवत्। उदाहरणं वदामि। मनः चक्षुः गृहीत्वा चक्षुरूपं यत् भावरूपं करणं तद्युक्तं सदैव मनः तत्र घटादिकं बोधयति। तद्वदेव अभावज्ञानमपि युक्तेन मनसा भवति। तर्हि चक्षुरादिना भवति इत्यर्थः। अनुपलब्धि सहकृतं मनः अभावज्ञानं न जनयति, अनुपलब्धेः अभावरूपत्वादिति तस्य आशयः। तत्र वदति तदपि न इति खण्डनं करोति। अभावज्ञानम् इन्द्रियेतरकरणकम् अभावज्ञानत्वात् अनुमेय अभावज्ञानवत् इति अस्माभिः प्रतिपक्षानुमानं क्रियते। इदम् अनुमानयुक्तम्। अभावज्ञानम् इन्द्रियभिन्नकरणकम् अभावज्ञानत्वात् अनुमेय अभावज्ञानवत्। पश्यन्तु, गुरुत्वाभावः अनुमीयते। वायो गुरुत्वं नास्ति इति अनुमीयते। गुरुत्वाभाव अनुमेयः एव वर्तते। तत् ज्ञानम् इन्द्रियभिन्नकरणकं वर्तते। तद्वत् अभावज्ञानमपि इन्द्रियभिन्नकरणकं भवतु इति प्रतिपक्षानुमानम् अस्माभिः वक्तुं शक्यते। इतः परं यत्तु इत्यनेन अन्यः पूर्वपक्षः क्रियते। अयं विषयः वरदराजेन उक्तः। वरदराजः न्यायकुसुमाञ्जलेः व्याख्याता। तेन तार्किकरक्षा इति ग्रन्थः कृतः। सः वदति अभावज्ञानम् इन्द्रियकरणकम्। अभावज्ञानम् इन्द्रियकरणकम्। कुतः? इन्द्रियदोषेण दूष्यमानत्वात्। इन्द्रिये दोषः वर्तते चेत् अभावज्ञानमपि दुष्टं भवति। यथा चक्षुर्दोषेण दूष्यमानं रूपज्ञानं चक्षुकरणकं, तथा इन्द्रियदोषेण दूष्यमानम् अभावज्ञानम् इन्द्रियकरणकमेव किल भवितुमर्हति इति। अर्थः कः इति चेत् अस्माकम् इन्द्रिये दोषः अस्ति चेत् पुरतः अङ्गुलीयकम् अस्ति चेदपि अङ्गुलीयकं नास्ति इति दुष्टज्ञानं भवति।
यथा चक्षुषी दोषः अस्ति चेत् रूपज्ञानमपि मिथ्याभूतं जायते, अन्यादृशं जायते इति। तत्र अनुपत्तिः उच्यते ग्रन्थकारेण न खलु इन्द्रियदोषस्य अभावभ्रमकारणम्। अभावभ्रमः भवति, अङ्गुलीयकम् अस्ति चेदपि अङ्गुलीयकं नास्ति इति अभावभ्रमः भवति। तादृशभ्रमं प्रति इन्द्रियदोषः न कारणं, योग्यताभ्रमः कारणम् इति एते लिखन्ति। अन्यत्र रूपादिभ्रमे चक्षुर्भ्रमः चक्षुर्दोषः कारणं भवतु, परन्तु अत्र तावत् तथा नास्ति। न खलु इन्द्रियदोषस्य अभावभ्रमकारणं योग्यताभ्रम एवात्र तत्कारणम् इतीरितम् इति। अयम् आशयः। योग्यताभ्रमः भवति चेत् अभावभ्रमो भवति, योग्यताभ्रमस्तु इन्द्रियदोषेण भवतु, चिन्ता नास्ति। अभावभ्रमं प्रति इन्द्रियदोषः न कारणम्। तत्र अन्यदपि अनुमानम् उच्यते। चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत् इति उच्यते। मनः सर्वं गृह्णाति, अभावमपि गृह्णाति, तद्वत् चक्षुरपि अभावं गृह्णातु इति चेत् तत्र वदति तानि सर्वाणि सम्बद्धस्यैव इन्द्रियस्य ग्राहकत्वात् अभावेन सम्बन्ध अनभ्युपगमात् विशेषण विशेष्य भाव रूप संबंधस्य च संबंधांतरपूर्वकत्व नियमात् विशेष विरुद्धानि तत्र इमानि अनुमानानि अयुक्तानि। पश्यन्तु, इन्द्रियत्वात् हेतोः चक्षुः अभावग्राहकम् इति उच्यते भवता। चक्षुः दृष्टान्ते चक्षुः पक्षः, मनः दृष्टान्तः। मनः तावत् सम्बद्धमेव गृह्णाति, मनसा असम्बद्धः न गृह्यते। तद्वत् अभावेन सम्बन्धः चक्षुषः नास्ति। नाम दृष्टान्ते इन्द्रियस्य स्वसम्बद्धग्राहकत्वं दृष्टं, पक्षे चक्षुषः स्वसम्बद्धग्राहकत्वमेव भवति। स्व असम्बद्ध स्व असम्बद्ध अभावग्राहकत्वं चक्षुषः नास्ति। तत्र पृच्छति चक्षुषः अभावेन साकं विशेषण विशेष्य भावः सम्बन्धः इति नैयायिकाः लिखन्ति किल इति चेत् विशेषण विशेष्य सम्बन्धः चक्षुषः अभावस्य च न स्वीक्रियते चेदपि अयं विशेषण विशेष्य भावः सम्बन्धान्तरपूर्वकः। पश्यतु, भूतले घटाभावः चक्षुषा गृह्यते, चक्षुषा गृह्यते। किमपि प्रष्टव्यं वा? भूतले घटाभावः चक्षुषा गृह्यते। चक्षुषा गृह्यते चेत् कथं गृह्यते? भूतलेन साकं चक्षुषा संयोगः, अनन्तरं भूतले अभावः विशेषणता सन्निकर्षेण वर्तते। तर्हि संयोग रूप संबंध पूर्वकत्वमेव विशेषण विशेष्य भावस्य स्वीक्रियते। साक्षात् चक्षुषः विशेषण विशेष्य भावः सन्निकर्षः अभावेन नास्ति इति। अतः विशेष विरुद्धः इति दोषः। पूर्वमेव उक्तम् इदं विशेष विरुद्धत्वम् ईश्वर अनुमान विषये। दृष्टान्ते यथा वर्तते तथैव साध्यमत्र साधयितुं शक्यते। प्रकृतं यत् साध्यं, प्रकृतः यः साध्य विशेषः तद्विपरीत व्याप्यवत्ता ज्ञानम् अस्ति चेत्
तद्विपरीतव्याप्यवत्ता ज्ञानम् अस्ति चेत् विशेषविरोधः इति उच्यते। प्रकृते अहं समन्वयं करोमि। इन्द्रियत्वात् इति हेतुना, इन्द्रियत्वहेतुना अभावग्राहकत्वं चक्षुषि साध्यते। अभावग्राहकत्वम् इति विशेषः भवता साध्यते। तद् विपरीतं किं भवति? सम्बद्धपदार्थग्राहकत्वम् इत्येव अस्माभिः दृष्टमस्ति। असंबद्ध अभावग्राहकत्वं भवता साध्यीकृतम्। असंबद्ध अभावग्राहकत्व विपरीतं सम्बद्धग्राहकत्वं तदेव दृष्टान्ते गृहीतम् इति यावत्। अपि चेन्द्रिय संबंध योग्यतैव हि वस्तुनः प्रत्यक्षत्व उपाधि स्यात् तद्व्याप्त्य सिद्धाः ततोऽखिलाः। तदेव वदति इंद्रिय संबंध योग्यता वस्तुनः प्रत्यक्षत्वे उपाधि। कश्चन पदार्थः प्रत्यक्षः भवति। कदा प्रत्यक्षः भवति? इंद्रिय संबंध योग्यत्वम् अस्ति चेत् प्रत्यक्षं भवति। इंद्रियत्वादेव पदार्थं गृह्णाति इंद्रियम् इति नास्ति। इंद्रिय संबंध योग्यता यत्र अस्ति तदेव वस्तु इंद्रियं गृह्णाति। गुरुत्वम् अस्ति। गुरुत्वम् अतीन्द्रियम् इति वदन्ति नैयायिकाः सर्वेपि वदन्ति। गुरुत्वं तावत् इन्द्रियेण गृह्यते वा? न गृह्यते। इंद्रिय संबंध योग्यता नास्ति। अपि च विशेषण विशेष्य भावः इति कश्चन संबन्धः चिन्तनीयः। प्रत्यक्ष अभावस्य प्रत्यक्षत्वे स्थिते सति विशेषण विशेष्य भावः सन्निकर्षः कल्पनीयः। विशेषण विशेष्य भावः सन्निकर्षः अस्ति चेत् अभावस्य प्रत्यक्षत्वं भविष्यति। अद्यापि न स्थितं तदेवाद्यापि न स्थितम्। अभावस्य प्रत्यक्षत्वमेव अद्यापि न स्थितम्। अपि च विशेषण विशेष्य भावः नास्त्येव। विशेषण विशेष्य भावः इति सन्निकर्षः नास्त्येव। कथम् इति चेत् भूतले अभावः। तत्र तयोः विशेषण विशेष्य भावः नास्ति। अभाव भूतले विशेषण विशेष्य भावरहिते संबंधान्तररहितत्वात् अन्य संबंधः नास्ति। अन्य संबंधः नास्ति चेत् विशेषण विशेष्य भावोऽपि नास्ति। विशेषण विशेष्य भावस्तु संबंधांतर मूलकः। अयम् आशयः अत्र ग्रन्थकर्तुः। पश्यतु, भूतलं घटवत् इति वदामः। भूतले घटः विशेषणं। कथं विशेषणत्वं? संयोगस्य सत्त्वात्। तत्र द्रव्यं जातिमत्, जातिः विशेषणं समवायस्य सत्त्वात्। अभावस्य अधिकरणस्य कोऽपि सम्बन्धः नास्ति चेत् मूलस्य अभावे विशेषण विशेष्य भावः कथं वक्तुं शक्यते इति आशयः। एवञ्च अभावस्य इन्द्रियस्य च विशेषण क्षन्तव्यम्। अभावस्य भूतलस्य च विशेषण विशेष्य भाव इति सन्निकर्ष एव नास्ति। प्रथमतः अभावस्य इन्द्रियस्य च साक्षात् सम्बन्धः नास्ति। विशेषण विशेष्य भाव इत्युक्तं भूतलद्वारापि न भवति। भूतलस्य अभावस्य च विशेषण विशेष्य भावः वक्तव्यश्चेत् किञ्चित् सम्बन्धः तत्र अपेक्षितः, सः नास्ति। किञ्च प्रतियोगी स्मृतिर्न स्यात् आदितो निर्विकल्पके ततश्च सविकल्पे नैव अभावज्ञानम् इच्छसि। नैयायिकाः किं वदन्ति? अभाव विषये निर्विकल्पकं नास्ति इति वदन्ति। दिनकरीये स्पष्टम्। अभाव विषये निर्विकल्पकं नास्ति। पश्यतु, प्रथमतः घटत्वज्ञानं निर्विकल्पकं भवति। अनन्तरं
घटत्व विशिष्ट घटज्ञानं सविकल्पकं भवति इति काचन प्रक्रिया वर्तते नैयायिकानां। तद्वत् अभावविषये निर्विकल्पकं नास्ति। प्रतियोगी स्मृतिर्न स्यात् आदितः प्रतियोगी ज्ञानं यदि न स्यात् तर्हि अभावज्ञानं न भवति। प्रतियोगी निरूपणाधीन निरूपणः इति अभावस्य विषये उदयनाचार्यः तत्र लिख्यते। प्रतियोगी ज्ञानं विना अभावज्ञानं न भवति। केवलं नास्ति इति किञ्चित् ज्ञानमस्ति वा? घटो नास्ति, पटो नास्ति। एवञ्च अभावज्ञानं जायमानं सविकल्पकमेव जायते इति भवतां मतम्। वयं पृच्छामः अभावः प्रत्यक्षो न भवति निर्विकल्पक अनर्हत्वात्। निर्विकल्पक अनर्ह पदार्थः कथं प्रत्यक्षः भवति? घटः पटः कुड्यं कुसूलं मठः एतत् सर्वं निर्विकल्पक गृहीतं वर्तते, सविकल्पकेनापि गृह्यते। घटस्य विषये यदि निर्विकल्पकं नास्ति घटस्य कथं प्रत्यक्षत्वम्? एवञ्च नैयायिकमते अनुपलब्धे पृथक् प्रमाणत्वं यत् खण्डितं तत् एतैः निरसितं वर्तते। प्राभाकरस्तु अभावाख्यं पृथक् वस्तुएव नास्ति इति आह। अतः सः वदति अनुपलब्धि प्रमाण चिंता किमर्थं कर्तव्या? अभाव प्रमेयः अस्ति चेत् किल प्रमाणम् अपेक्षितम्। अभाव इति पृथक् प्रमेयमेव नास्ति। अतः अभाव ग्रहणार्थं किं प्रमाणम् इति चिंता न कर्तव्या इति। तमपि अपाकरिष्यामः पदार्थानां समर्थने। प्रमेय भागे वयं तावत् अभाव इति कश्चन अतिरिक्त पदार्थः स्वीकर्तव्यः इति ब्रूमः। तदेवं निष्प्रतिद्वन्द्व षट्प्रमाणी समर्थिता प्रतिद्वन्द्वरहिततया षट्प्रमाणी षण्णां प्रमाणानां समाहारः समर्थितः भवति। तत्र केचन वदन्ति संभवः ऐतिह्यञ्च प्रमाणम् इति। संभवो नाम ते अनुमाने च शाब्दे च चोरवृत्तिम् उपाश्रिताः इति वदन्ति। अत्र काठिन्यं किमपि नास्ति। सहस्रसङ्ख्यायां शतसङ्ख्या अन्तर्गता इति ब्रूमः। संभवः 100 रूप्यकाणि मम सविधे वर्तन्ते चेत् 50 रूप्यकाणि वर्तन्ते इति वक्तव्यं किमपि नास्ति। तत्र परिमाणम् अस्ति। आढक परिमाण तण्डुलः मम सविधे वर्तते चेत् प्रस्थ परिमाण तण्डुलः अस्ति इत्येव। चतुःप्रस्थम् अथ आढकम् इति उच्यते। चतुःप्रस्थम् अथ आढकम् इति। इदं तु संभव प्रमाणम् इति ते वदन्ति। तत्र इदं स्वच्छचेतसः शुद्धचेतसः पुरुषः अनुमान प्रमाणे अंतर्भावयन्ति। अत्र विचारः महान् अपेक्षितः नास्ति। एवमेव ऐतिह्यम् इति अस्ति। ऐतिह्यं नाम अज्ञातवक्तृकः वाक्यविशेषः ऐतिह्यम्। इह वटे यक्षस्तिष्ठति। वटे वटे वैश्रवणस्तिष्ठति। ग्रामेषु तथा पूर्वमाहुः स्म। किमिति अत्र वृक्षे पिशाचः अस्ति, वेताळः अस्ति इत्यादिकं वदन्ति स्म। तत्तु अज्ञातमूलवक्तृकः सः। तत्तु प्रमाणं वा न वा इति चेत् तत्र प्रायः मूलराहित्याद् अप्रमाणं भवति। परन्तु कृष्णरामादिकथायां का कथा इति चेत् तत्र स्मृतिवत् आप्तोक्तिप्रसिद्ध्या मूलं वर्तते। तत्र महर्षिणा वाल्मीकिसम्भवेन तत्तु सम्पूर्णं रामायणं पठितं। व्यासेन
महाभारतं रचितं तत्र मूलवक्ता तु वर्तते, तत्र ऐतिह्यं नास्ति, अतः तत्र शाब्दप्रमाणं तत्र भवितुम् अर्हति। पुरुषोत्कर्ष साधनम् इति ग्रन्थे न्यायनिर्णयकारेण कृष्णादिवृत्तान्तानां साधुता साधु समर्थिता इति वदन्ति। अत्र रामषड्युक्तयो लोके याभिः सर्वो अनुदृश्यते इति तत्र रामायणे पठितमस्ति। इदं शास्त्रदीपिकायामपि अनूदितम्। अत्रापि ग्रन्थकारः वदति रामषड्युक्तयो लोके याभिः सर्वो अनुदृश्यते इति रामायणेऽप्युक्तं, तस्मात् सर्वं सुमङ्गलम्। एतावत्पर्यन्तं भट्टतरी उपाख्येन नारायण पंडितेन प्रमाणनिर्णयः कृतः वर्तते। मानमेयोदये प्रमाणभागः एतावत्पर्यन्तं तेन महाभागेन कृतः। प्रमेय विषये वयं पश्यामः इतः परं। वस्तुतः मया प्रमाण विषये ग्रन्थस्थं सर्वमपि नोक्तं वर्तते, किन्तु प्रायः विषयाः केऽपि न त्यक्ताः इति अहं भावये। कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु।